शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीं गीतायाः पञ्चदशाध्यायं पठामः। पञ्चदशाध्याये पञ्चमश्लोकः अस्माभिः पूर्वकक्षायां पठितः। निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्याः विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः एतादृशाः पुरुषाः कुत्र गच्छन्ति इत्युक्ते पदम् अव्ययं तत्र गच्छन्ति इति श्रीकृष्णः उक्तवान्। अस्मिन् अध्याये किं दृष्टम् अत्र प्रप्रथमं संसारवृक्षस्य वर्णनं कृतं। संसारवृक्षस्य छेदनं करणीयम् इत्यपि उक्तम्। छेदनं के कुर्वन्ति इत्युक्ते ये जनाः परमात्मानं प्रपद्यन्ते तमेव चाद्यं पुरुषं प्रपद्ये इत्युक्तरीत्या परमात्मानं ये जनाः प्रपद्यन्ते ते संसारवृक्षं छित्त्वा ते परमं पदं प्राप्नुवन्ति इति। कीदृशाः पुरुषाः परमात्मनः प्रपत्तेः अनन्तरं किं भवति तेषां? परमात्मनः प्रपत्ति इत्युक्ते शरणागतिं गच्छामः। शरणागतिं गच्छामः चेत् अस्माकं किं भवति? अस्मासु कीदृशं परिवर्तनं भवति इत्युक्ते निर्माणमोहाः भवन्ति जनाः, जितसङ्गदोषाः भवन्ति, अध्यात्मनित्याः भवन्ति, विनिवृत्तकामाः भवन्ति, द्वन्द्वैर्विमुक्ताः भवन्ति। एवं भूत्वा ते किम् अमूढाः सन्तः तेषां मोहः इत्युक्ते अज्ञानम् अपगच्छति। अज्ञानस्य अपगतेः अनन्तरमेव किं भवति? अव्ययं पदं गच्छन्ति। अव्ययं गच्छन्ति इत्युक्ते कुत्र किमपि स्थानं न प्राप्नुवन्ति। गच्छन्ति इत्युक्ते ज्ञानमेव प्राप्नुवन्ति इति। ज्ञानावस्था एव तत्र वर्णिता अस्ति, न तु किमपि गन्तव्यं स्थानम्। अग्रिमश्लोके अपि गन्तव्यं स्थानं नास्ति। यद् गत्वा न निवर्तन्ते इति श्रीकृष्णः अग्रिमश्लोके वक्षति। परन्तु तत्रापि तत्र गन्तव्यं स्थानं नास्ति, परन्तु ज्ञातव्यमेव एवं। यत् ज्ञात्वा पुनः अज्ञानगर्ते न पतति। गर्त इत्युक्ते गुन्त, पिट् इति वदामः। पिट् गर्तपुरी इति वदन्ति। गुण्टूरु इति पट्टणस्य नाम गर्तपुरी इति वदन्ति। एवं संस्कृतपण्डिताः एवं वदन्ति। अतः अज्ञानगर्ते न पतन्ति। ज्ञानप्राप्तेः अनन्तरम् अज्ञानगर्ते न पतन्ति इति अत्र विषयः। अनन्तरश्लोकः इत्युक्ते श्लोकः श्रीनिवास कृपया पठतु। न तद्भासयते। आचार्य। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। तत्र पदविभागः एवमस्ति। न तत् भासयते सूर्यः। तत् इति शब्दस्य अर्थः यत् पदं पूर्वश्लोके उक्तं। गच्छन्ति अमूढाः पदम् अव्ययं तत् इति उक्तं खलु। पदम् इत्युक्ते स्थानं, गन्तव्यं प्राप्तव्यं स्थानम् इति सामान्यार्थः। परन्तु यद् गत्वा यत् प्राप्य इति। यद् न तत् भासयते सूर्यः न शशाङ्कः न पावकः यत् गत्वा न निवर्तन्ते तत् धाम परमं मम। मम धाम परमं धाम। तत्र गत्वा पुनः जनाः न निवर्तन्ते इति। मम परमं धाम ये जनाः प्राप्नुवन्ति ते पुनः न निवर्तन्ते। न निवर्तन्ते इत्युक्ते संसाराय न निवर्तन्ते इति। अस्माकं किं भवति? वयं सर्वे जनाः कर्माणि कुर्मः। कर्मणां फलस्य अनुभवार्थं जन्मानि प्राप्नुमः। पुनः पुनः जन्म, पुनः पुनः मरणम् इत्यादिकं भवति खलु। एवं, परन्तु एवं परमात्मनः धामं गत्वा, परमात्मनः धाम इत्युक्ते वैकुण्ठम् इति किमपि लोकम् अत्र लोकस्य भावना न मास्तु। वैकुण्ठम् इत्युक्ते ब्रह्मज्ञानम् इति वदामः चेत् तद् उक्तमेव। वैकुण्ठम् इत्युक्ते यत्र कुण्ठितं न भवति। विगता कुण्ठ इति। यत्र किमपि कुण्ठ नास्ति, अर्थात् किमपि अज्ञानस्य लेशः अपि न भवति।
तदेव वैकुण्ठम् इति ज्ञानावस्थां यदि वयं वर्णयामः वैकुण्ठम् इत्युक्ते तत्र एव ज्ञानावस्था एवमेव कैलासम् इत्युक्ते तत्रापि ज्ञानावस्था इति वर्णयामः चेत् उत्तममेव परन्तु कैलासमित्युक्ते कैलासः इत्युक्ते कश्चन पर्वतविशेषः कुत्र तत्र पार्वती परमेश्वरौ तत्र नृत्यतः इत्येवं स्वीकुर्मः चेत् तत् सम्यक् नास्ति समीचीनः अर्थः नास्ति एवमेव वैकुण्ठम् इत्युक्ते तत्र सप्तद्वाराणि सन्ति तत्र अन्तः प्रवेष्टव्यं तत्र सनकसनन्दनादयः भवन्ति न सनकसनन्दनादयः न विजयौ भवतः इत्येवं वयं भावयामः चेत् तत् अन्यदेव तत्र रिलिजन् मध्ये आगच्छति तत् सर्वमपि रिलिजन् इति स्तरे आगच्छति परन्तु वेदान्तस्तरे वैकुण्ठम् इत्युक्ते तद्धाम परमं मम इत्युक्ते वैकुण्ठं धाम इत्युक्ते यत्र कुण्ठा किमपि नास्ति न कश्चित् न किमपि कुण्ठितं तत्र वर्तते न किमपि अज्ञानं न किमपि वर्तते अज्ञानस्य लेशोऽपि न वर्तते तत् स्थानम् इति अस्माभिः स्वीकरणीयम् न तादृशं तत् धाम इत्युक्ते स्थानमित्येव धाम इत्युक्ते स्थानं न तत् धाम परमं मम धाम इत्युक्ते स्थानम् इति वा अथवा पदम् इति वा मधुसूदन सरस्वती महाशयाः लिखन्ति ज्योतिः इति लिखन्ति धाम इत्युक्ते ज्योतिः अत्र धामः इत्युक्ते ज्योतिः अथवा चैतन्यम् इत्येव स्वीकर्तव्यम् इंटेलिजेंस इति आङ्ग्लभाषायां वदामः खलु कान्शियस्नेस् इति वा चैतन्यम् इति वा स्वीकरणीयं ज्योतिः इत्युक्ते चैतन्यम् इति तत्र ते धाम इति शब्दस्य ज्योतिः इति लिखन्ति स्वयं ज्योतिः इति यदा वदामः स्वयं ज्योतिशब्दस्य अर्थः कः तत् भासयितुम् अन्यस्य प्रकाशकस्य अपेक्षा नास्ति इति स्वयं प्रकाशकः इति स एव सर्वान् अन्यान् प्रकाशयति स एव सर्वान् अन्यान् तज्ज्योतिः एव सर्वान् अन्यान् प्रकाशयति तत् भासयितुम् अन्यस्य ज्योतिषः अथवा दीपस्य वा किं कस्यापि वा किम् अपेक्षा नास्ति इति अत्र विषयः इदानीं पश्यामः न तत् भासयते सूर्यः भासयते इत्युक्ते प्रकाशयते इति भा शब्दस्य अर्थः कः प्रकाशयति खलु न तत् भासयते सूर्यः सूर्यः सूर्यशब्दस्य अर्थः तत्र सूर्यशब्दस्य अर्थः कः सूर्यः इत्युक्ते अस्माकं नेत्रेन्द्रियस्य अधिष्ठानदेवता इति वेदान्तशास्त्रे अस्माकं सर्वेषाम् इन्द्रियाणां कर्मेन्द्रियाणां ज्ञानेन्द्रियाणां च अधिष्ठानदेवताः सन्ति तत्र यदि वयं किं वेदान्तग्रन्थाः उदाहरणतया निसर्गदत्त न निश्चलानन्द महाराजस्य पुस्तकं पठामः चेत् तत्र इन्द्रियाधिष्ठानदेवताः सन्ति मनसः अधिष्ठानदेवता इत्युक्ते चन्द्रः हस्तस्य अधिष्ठानदेवता इत्युक्ते इन्द्रः एवमेव पादस्य अधिष्ठानदेवता इत्युक्ते विष्णुः इत्येव एवमेव चक्षुषः अधिष्ठानदेवता कः इत्युक्ते सूर्यः अत्र केवलम् एकमेव इन्द्रियम् उक्तं परन्तु सर्वाणि इन्द्रियाणि अत्र स्वीकरणीयानि भवन्ति एकम् उक्तं चेत् सर्वेषाम् उपलक्षणमिति वदामः एकम् उक्तं चेत् अन्येषां सर्वेषामपि अनुक्तानां सर्वेषामपि उपलक्षणम् इति अस्माभिः स्वीकर्तव्यम् यत् न तद्भासयते सूर्यः इत्युक्ते इन्द्रियाणां सर्वेषाम् इन्द्रियाणाम् उपलक्षणम् अर्थात् इन्द्रियैः न गृह्यते इति यत् वयं ब्रह्म इति वदामः अथवा ब्रह्मतत्त्वमिति वदामः तत् इन्द्रियैः न गृह्यते इति न तद् भासयते सूर्यः इत्युक्ते यद्यपि एकमेव इन्द्रियमुक्तं सर्वाणि इन्द्रियाणि तत्त्व स्वीकरणीयानि अत एव उपलक्षणमिति वदामः एवमेव न शशाङ्कः न पावकः इति शशाङ्कः इत्युक्ते अर्थः कः शश शब्दस्य अर्थः कः शश इत्युक्ते राबिट् इति राबिट् शश यस्य अङ्कः इत्युक्ते दट् स्पाट् इति वदामः शश रूपेण अङ्कः यत्र विद्यते सः शशाङ्कः यस्मिन् विद्यते सः शशाङ्कः इति खलु यद्यपि केचित् कलङ्कमिति पश्यन्ति शशाङ्क इति कलङ्कमिति पश्यन्ति किमपि वा भवतु शशाङ्कः इत्युक्ते चन्द्रः इति चन्द्रः कस्य अधिष्ठानदेवता इत्युक्ते मनसः अधिष्ठानदेवता अत एव लूनाटिक् इति शब्दाः प्रयोगे सन्ति खलु
लूनार् कैलेण्डर् इति वदामः। एवमेव लूनटिक् इति वदामः। अर्थात् चन्द्रस्य प्रभावेन, चन्द्रस्य प्रभावेन किमपि वा तत्र लूनसि इत्यादिकं भवति इत्यादि वदन्ति। एवमेव न शशाङ्कः इत्युक्ते मनसा न गृह्यते इति। इन्द्रियैः न गृह्यते, तत् मनसापि न गृह्यते। एवमेव न पावकः। पावकः कः? पावकः इत्युक्ते पव पवति। पव धातोः अर्थः कः? टु प्यूरिफै इति। पव धातोः अर्थः टु प्यूरिफै। पावकः इत्युक्ते यः पावनं करोति इति पावकः। अस्मान् सर्वानपि पावनं करोति। पावकः इत्युक्ते वायोः अपि अर्थः वर्तते। पवनजात इति वदामः। पवनजातः अथवा पावनिः इति वदामः। पवनस्य पुत्रः पावनिः इति। पवनः इत्युक्ते वायुः अपि वर्तते। कुत्रचित् जलस्यापि प्रयोगः वर्तते। कुत्रचित् अर्थ अस्मिन् सन्दर्भे पावकः इत्युक्ते अग्निः। अग्निः अग्निः अत्र स्वीकरणीयः। एवं न पावकः। अग्निः कस्य अधिष्ठानदेवता इत्युक्ते वाचः अधिष्ठानदेवता। अग्निर्वाग् भूत्वा मुखं प्राविशतु इति कुत्रचित् उपनिषद्वाक्यं वर्तते। अग्निर्वाग् भूत्वा मुखं प्राविशतु, प्रायः ऐतरेय उपनिषत् इति मन्ये। तत्र एकं वाक्यं वर्तते। किम्? अग्निः इति वाक् रूपेण अग्निर्वाग् भूत्वा मुखं प्राविशतु, मुखे प्राविशति इति अत्र वर्तते। अर्थात् इन्द्रियैः न गृह्यते, मनसा न गृह्यते, वाचा न वक्तुं शक्यते, वाचा न वर्णयितुं शक्यते इति। मनो वाचा एवं तत्र विषयः। यत् गत्वा न निवर्तन्ते। यत् गत्वा न निवर्तन्ते इत्युक्ते यत् स्थानं प्राप्य अथवा यत् धाम प्राप्य, यत् ज्ञानं प्राप्य इति। स्थानमिति विस्मरतु। यत् गत्वा यत् भावं प्राप्य इति। यत् धाम प्राप्य, यत् भावं प्राप्य न निवर्तन्ते। न निवर्तन्ते इत्युक्ते पुनः संसारे न आगच्छन्ति इति शब्दस्य अर्थः कः? मम पुत्री, मम भार्या, मम पुत्रः, मम गृहम् इत्यादि भावनाः मनसि नागच्छन्ति इति। न निवर्तन्ते। तत् धाम परमं मम। तत् धाम इति शब्दस्य अर्थः कः? तत्र नीलकण्ठव्याख्यायां मम धामः इति किमपि स्थानं नास्ति। तत्र धामः इत्युक्ते संस्कृतभाषायां राहोशिरः इति एकः प्रयोगः वर्तते। राहोशिरः इति। राहुः वर्तते, शिरः वर्तते। राहुः अन्यः, शिरः अन्यः इति न। राहुरेव शिरः, शिरः एव राहुः इति खलु। तत्र यदा विष्णुः तस्य राक्षसस्य शिरः कर्तनं कृतवान् आसीत्, तदानीं राहुः केतुः इति। केतुः इत्युक्ते तूष्णीं, तत्र शरीरमेव वर्तते, शिरः नास्ति। राहोः शिरः इत्युक्ते राहुः इत्युक्ते केवलं राहुरेव वर्तते, परन्तु शरीरं न वर्तते इत्येव। राहोः शिरः इत्युक्ते राहुरेव शिरः, शिरः एव राहुः। अत एव राहोः इति षष्ठी विभक्ति वर्तते खलु। तत्र अभेदे षष्ठी इति वदन्ति। अभेदे षष्ठी इति वदन्ति। एवं राहोशिरः इतिवत् तद्धाम मम धाम इत्युक्ते अहमेव तत् इति। अर्थात् मां यः जानाति इति। माम् इत्युक्ते परमात्मानं यः जानाति इति। मम धाम इति यदा श्रीकृष्णः वदति, तदानीं राहोशिरवत् किं तत्र अभेदे षष्ठी स्वीकरणीया इति नीलकण्ठव्याख्यायां वर्तते। एकवारं व्याख्यामपि पश्यामः। मधुसूदनसरस्वत्याः व्याख्यायां किमस्ति? न पावकः इत्युक्ते तत्र सूर्यादीनां तत्र प्रकाशन असामर्थ्यमः, तद्धाम ज्योतिः स्वयं प्रकाशम् इत्यादिकम्। एवं तस्य भासा सर्वमिदं विभाति। तत्र सर्वेषु शङ्कराचार्याणां भाष्ये नास्ति, परन्तु अन्यभाष्येषु किम् व्याख्यासु किं वर्तते इत्युक्ते उपनिषद्वाक्यानि तत्र उदाहृतानि। उपनिषद्वाक्यानि इत्युक्ते कठोपनिषदि मन्त्रः वर्तते। एवमेव मुण्डकोपनिषदि अपि एक एव स एव मन्त्रः वर्तते। मन्त्रः एवमस्ति। वयं सर्वे जानीमः, देवतार्चनसमये वयं यदा दीपाराधनं कुर्मः तदानीं तं श्लोकं पठामः। किं तत्? न तत्र सूर्यो भाति, न चन्द्रतारकं, नेम विद्युतो भान्ति, कुतोऽयमग्निः, तमेव भान्तमनुभाति सर्वं, यस्य भासा सर्वमिदं विभाति इति अत्र मन्त्रः वर्तते। तस्य अर्थः कः? सर्वेषां भासकः, सर्वेषां प्रकाशकः कः इति अत्र विषयः। सर्वेषां प्रकाशकः इति अर्थः, अर्थात्
प्रश्नस्य अर्थः कः? उदाहरणतया वयम् अस्माकं पुरतः इन्द्रिय अस्माकं पुरतः अनेकानि वस्तूनि पश्यामः। अत्र वस्तूनां दर्शने किं तत्र प्रमाणम् इत्युक्ते किं तत्र प्रकाशकं वस्तूनां प्रकाशकं किम् इत्युक्ते मम इन्द्रियाणि एव। किमपि अहं जिघ्रामि, किमपि आस्वादनं करोमि, किमपि पश्यामि, किमपि शृणोमि, मम इन्द्रियाणि अत्र इन्द्रियविषयान् गृह्णन्ति। मम इन्द्रियाणि एवमेव इन्द्रियं वस्तूनां प्रकाशकः कः इत्युक्ते इन्द्रियं प्रकाशकम् इन्द्रियम्। परन्तु इन्द्रियं वर्तते, परन्तु मनः कुत्रापि वर्तते। मम पुरतः एव किमपि वस्तु वर्तते, परन्तु मम मनः अन्यत्र वर्तते। तदानीं किं भवति? वस्तूनां ग्रहणं न भवति। अर्थात् मनः एव इन्द्रियाणां प्रकाशकः। मनः एव इन्द्रियाणां प्रकाशकः। मनसः प्रकाशकः कः? मनः अपि अन्यत्र वर्तते। मनसः प्रकाशकः कः? बुद्धिः। बुद्धिः एव मनसः प्रकाशकः इति। बुद्धिः इत्युक्ते किं? बुद्धेः प्रकाशकः इत्युक्ते किं? धियो यो नः प्रचोदयात् शुद्धचैतन्यमेव बुद्धेः प्रकाशकः। धियो यो नः प्रचोदयात् इति बुद्धेः प्रकाशकः कः इत्युक्ते तत् परमात्मचैतन्यमेव समष्टिबुद्धेः आरभ्य व्यष्टिबुद्धिपर्यन्तं। समष्टिबुद्धिः इत्युक्ते किं? मायावच्छिन्नं चैतन्यमिति माया इति उपाधिः वर्तते। तत्रापि उपाधिः अत्रापि उपाधिः एव। अस्माकं शरीरेन्द्रियसङ्घातः अपि उपाधिरेव। उपाधिः इत्युक्ते आङ्ग्लभाषायां वयं किं वदामः? डीलिमिटिङ्ग् अड्जङ्क्ट् इति वदामः। डीलिमिटिङ्ग् अड्जङ्क्ट् इति शब्दः कीदृशमस्ति इत्युक्ते उपाधिः इति शब्दः एव सुलभः एव दृश्यते। उपाधिः इत्युक्ते शरीरेन्द्रियसङ्घातवशात् चैतन्यम् अन्यरूपेण दृश्यते। यथा किं किमपि किं तत्र क्रिस्टल् इति वदामः वर्तते खलु। तत् स्वीकरोतु। तत्र तस्य पार्श्वे एकं रक्तवर्णं पुष्पं स्थापयतु। तदानीं किं भवति? स्फटिकमपि रक्तवर्णं दृश्यते। यद्यपि स्फटिकं तस्य किमपि वर्णं नास्ति, तत्र वर्णरहितं वर्तते, तथापि यदि नीलं पुष्पं तत्र स्थापितं चेत् स्फटिकमपि नीलं दृश्यते। रक्तवर्णं पुष्पं तत्र स्थापितं चेत् रक्तवर्णं दृश्यते। अत्र रक्तवर्णं रक्तपुष्पम् अथवा नीलं पुष्पं किं भवति? तत्र उपाधिः इति वदामः। उपाधि समीपे स्थित्वा स्वस्य गुणान् अन्यस्मिन् आधानं कुर्वन्ति इति। आधानं करोति अथवा आधानं कुर्वन्ति। स एव तदेव उपाधिः इति। उपाधिशब्देन समीपे स्थित्वा स्वस्य गुणान् अन्यत्र आधानं करोति इति। एवम् अत्र शरीरेन्द्रियसङ्घातः इति उपाधिः एव। अत्र किं बुद्धिः? अस्माकं बुद्धिः इत्युक्ते किं? बुद्धिः इत्यपि जडा खलु। अस्माकं मनः बुद्धिः इन्द्रियाणि सर्वाण्यपि जडानि एव। बुद्धेः प्रकाशकः कः इत्युक्ते बुद्धेः प्रकाशकः आत्मचैतन्यमेव इति अत्र विषयः। बुद्धिः इति मनसः भेद एव खलु। मनोबुद्ध्यहङ्कार तत्त्व अहङ्कार किं मनोबुद्ध्यहङ्कार मनोबुद्धि चित्तानिनाहम्। क्षम्यतां। मनोबुद्ध्यहङ्कार चित्तानिनाहम्। मनः अपि बुद्धिः अपि अहङ्कारः अपि चित्तमपि एतानि सर्वाण्यपि डिफरेंट लेयर्स ऑफ द माइंड इति वक्तुं शक्नुमः। एवं बुद्धिः अपि जडा एव। अत एव बुद्धेः प्रकाशकः कः इत्युक्ते चैतन्यमेव इति। एवमेव ईश्वरस्य प्रकाशकः कः? ईश्वरचैतन्य। ईश्वरः इत्युक्ते मायावच्छिन्नं खलु। मायायाः प्रकाशकः कः इत्युक्ते आत्मचैतन्यमेव। चैतन्यस्य प्रकाशानन्तरमेव ईश्वरः भवति। तावत्पर्यन्तं केवलं माया जडा प्रकृतिः एव। चैतन्यस्य प्रकाशानन्तरमेव प्रतिभासानन्तरमेव तत्र किं भवति? तत्र ईश्वरः इति भवति। एवं सो बुद्धेः प्रकाशकः सः, अर्थात् सर्वेषां प्रकाशकः परं ब्रह्म एव, परमात्मा एव इति यत्र विषयः। चैतन्यमेव बुद्धेः प्रकाशकः इति। तद्धाम परमं मम इति अत्र कठोपनिषद्वाक्यं। कठोपनिषदेपि अयमेव मन्त्रः वर्तते। मुण्डकोपनिषदि अपि अयमेव मन्त्रः वर्तते। तत्र मन्त्रस्य उल्लेखनम् अथवा उदाहरणं तत्र व्याख्यासु तत्र दत्तम्। ब्रह्मैव सर्वेषां ज्योतिषां ज्योतिः इत्यपि शब्दः तत्र व्याख्यायां लिखितमस्ति। ज्योतिषां ज्योतिः, ज्योतिषां सर्वेषामपि ज्योतिः इति। सूर्यः एकः ज्योतिः, चन्द्रः एकः ज्योतिः इति वयं स्वीकुर्मः चेत्
सर्वेषां ज्योतिः कः इत्युक्ते चैतन्यमेव। अयं सूर्यः, अयं चन्द्रः, अयं दीपः इति कः वक्तुं शक्नोति? चैतन्यमेव वक्तुं शक्नोति। अत एव चैतन्यमेव सर्वेषां प्रकाशकः इति अत्र तत्र उक्तं। नीलकण्ठः व्याख्यायां किम् अन्यदपि लिखितमस्ति, यत् चक्षुमनो इति। किं लिखन्ति इत्युक्ते यत् चक्षुषा न गृह्यते, वाचा वा मनसा वा अगम्यं, तत्तु स्थूलसूक्ष्मकारणप्रपञ्चातीतं सर्वविशेषरहितम् इति ते लिखन्ति। नीलकण्ठव्याख्यायां सर्वविशेषरहितम् इति ते लिखन्ति। एवम् अत्र स्वयं प्रकाशः परमात्मा इति अत्र विषयः, अस्मिन् श्लोके विषयः। तद्धाम इति स्थानमिति न चिन्तनीयं, तत् अस्माकं ज्ञानप्राप्तिरेव। तद्धाम इत्युक्ते किमपि स्थानम् इति न चिन्तनीयं। राहुः शिरवत् राहुरेव शिरः, एवमेव मम स्थानम् इत्युक्ते मां प्राप्नुवन्ति, अर्थात् परमात्मानं प्राप्नुवन्ति इति अत्र विषयः। अनन्तरश्लोकं पठतु श्रीनिवास। ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। पूर्वश्लोके गन्ता गमनम् इति वर्तते खलु। गन्ता इत्युक्ते द पर्सन् हू गोस्, गम्यम् अथवा गन्तव्यं स्थानं किम् इत्युक्ते परमात्मा इति तत्र वर्तते। गन्ता जीवः, गम्यं किम् अथवा गन्तव्यं किम् इत्युक्ते ब्रह्म अभिन्नत्वम् इति एकस्यां व्याख्यायां वर्तते। ब्रह्म अभिन्नत्वम्। अत्र किं तत्र तत्र आब्स्टिकल् किं वर्तते, तत्र अवरोधः कः इत्युक्ते अस्माकम् अज्ञानमेव अवरोधः। अज्ञानमेव यवनिकावत्। यवनिका इत्युक्ते कर्टन् इति वदामः खलु। अत एव देवालयेषु वयं वदामः तेरतीयगराद इति। लोनि तेरतीयगराद इति त्यागराजस्य गीतमपि वर्तते। तेर इत्युक्ते अर्थः कः? अत्र अज्ञानमेव यवनिका, अज्ञानमेव यवनिकारूपेण वर्तते। तां यवनिकाम् अपसारय इति अत्र प्रार्थना वर्तते। अत्र अनन्तरश्लोके अर्थात् सप्तमश्लोके एव किमस्ति? मम एव अंशः जीवलोके जीवभूतः। जीवलोके इति एकः शब्दः, जीवभूतः इति एकः शब्दः, सनातनः। मनःषष्ठानि इति एक एव शब्दः, मनःषष्ठानि इन्द्रियाणि इति। मनःषष्ठानि इति एक एव शब्दः, इन्द्रियाणि प्रकृतिस्थानि इति एक एव शब्दः, कर्षति। किम् अत्र अर्थः कः? जीवभूतः सनातनः ममैव अंशः इति। मम एव अंशः, मम इत्युक्ते मम शब्दस्य अर्थः कः? अत्र परमात्मा, परब्रह्म इत्येव, शुद्ध ब्रह्म। शङ्कराचार्याणां भाष्ये परमात्मनः नारायणस्य इति लिखन्ति। परमात्मनः नारायणस्य इत्युक्ते नारायणः इत्यत्रापि वयं तत्र कुत्रचित् नारायणः वर्तते इति न स्वीकरणीयं। नारायणः वा विष्णुः इति वा परमात्मा इत्येव अत्र स्वीकरणीयः। परमात्मनः तत्र निर्गुणब्रह्म एव स्वीकरणीयम्। मम एव अंशः, अंशः निर्गुणं ब्रह्म इत्युक्ते निरवयवम् अनन्तम् इति वदामः खलु। निरवयवस्य अंशः कः इति अग्रे आगच्छति। अग्रे इत्युक्ते व्याख्यासु वयं पठिष्यामः। ममैव अंशः जीवलोके, अस्मिन् जीवलोके इत्युक्ते जीवलोकः इत्युक्ते वयं सर्वे, अत्र प्रपञ्चः एव जीवलोकः। जीवः इत्युक्ते न केवलं मनुष्यः, अपि तु पिपीलिकायाः आरभ्य सर्वे सर्वे जन्तवः सन्ति खलु, ते सर्वे अपि जीवाः एव। अयं लोकः सर्वेषां जीवानामपि किं कर्म भोगस्थानं। केवलं मनुष्याणां कर्म कर्तुमपि तत्र स्थानं, कर्मभूमिः। मनुष्याणां केवलं कर्मभूमिः, अन्येषां सर्वेषां भोगभूमिः एव। यथा कुक्कुटः वर्तते, कुक्कुरः वर्तते, किमपि सूकरः वर्तते, सर्वे जन्तवः प्राकृतकर्म कर्मफलमेव अनुभवन्ति, तत्र भोगभूमिः। परन्तु अस्माकं कर्मभूमिः भोगभूमिः द्वयमपि। प्रपञ्चः मनुष्याणामेव कर्मसु अधिकारः खलु। अतः मनुष्याणां विषये कर्मभूमिः भोगभूमिः इति। अत्र जीवलोके इत्युक्ते प्रपञ्चे इत्येव। प्रपञ्चे जीवभूतः इत्युक्ते मम एव अंशः जीवरूपेण तत्र स्थापितः इति। तत्र स्थापितः इत्युक्ते तत्र प्रविष्टः इति वा।
जीवरूपेण तत्र अवस्थितः इति, जीवरूपेण तत्र स्थितः इति वा, जीवरूपेण तत्र प्रकटितः इति वा। ममैवांशो जीवलोके जीवभूतः। कीदृशः अयं जीवः इत्युक्ते सनातनः इति वदन्ति। सनातनः इति शब्दस्य शङ्कराचार्याः चिरन्तनः इति लिखन्ति। चिरन्तनः इत्युक्ते अनादिकालादारभ्य जीवः कदा, जीवस्य आरम्भः कदा जातः इत्युक्ते अनादिकालादारभ्य, यथा अनादि माया अनादिः अनादिः एवमेव माया इत्युक्ते किं, मायावच्छिन्नं चैतन्यं वर्तते। माया इति यदा परमात्मा ब्रह्म इति यदा वदामः, ब्रह्म अनादि एव। ब्रह्म यदा वर्तते, ब्रह्मणः शक्तिः अपि तदा वर्तते, तदा तदा आरभ्य वर्तते एव। अर्थात् अनादिकालात् माया अपि वर्तते, अनादिकालात् मायावच्छिन्नं चैतन्यमपि वर्तते। अर्थात् मायावच्छिन्नं चैतन्यम् ईश्वरः, ईश्वरः यदा वर्तते तदा आरभ्य जीवाः अपि सन्ति। अत एव अस्माकं सृष्टेः मूलं कदा इत्युक्ते सृष्टेः मूलं वक्तुं न शक्नुमः। अत एव अनादिः अनादिः इति वदामः। परन्तु जीवस्य अन्तः भवति, जीवस्य अन्तः भवति कदा भवति, अज्ञानस्य निवारणं यदा भवति तदा जीवस्य अन्तः भवति। अन्येषां सर्वेषामपि अज्ञानं वर्तते एव, अन्येषां सर्वेषां जीवानां प्रपञ्चः वर्तते एव। परन्तु यः ज्ञानी भवति तस्य दृष्ट्या प्रपञ्चः नश्यति, तस्य दृष्ट्या प्रपञ्चः ब्रह्मरूपेण सः पश्यति इति अस्माकं सिद्धान्तः। एवं ममैवांशो जीवलोके जीवभूतः सनातनः चिरन्तनः इति शङ्कराचार्याः वदन्ति। चिरन्तनः अनादिः एव, परन्तु तस्य ज्ञानप्राप्तेः अनन्तरम् अन्तः वर्तते। एवम् अनन्तरं च किं, सः किं करोति सः जीवः, मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति इति। मनःषष्ठानि, मनःषष्ठानि शब्दस्य अर्थः कः? मनः षष्ठं येषां तानि इति यत्र शङ्कराचार्याणां भाष्ये ते सर्वदा विग्रहवाक्यमपि ददति खलु। मनःषष्ठानि जलसूर्यकः मनःषष्ठानि इति कुत्र अन्यत्र अत्र न दत्तं, परन्तु अत्र मनःषष्ठानि इन्द्रियाणि, तत्र अर्थः कः इत्युक्ते मनः षष्ठं येषां, मनः पञ्च इन्द्रियाणि सन्ति, पञ्च इन्द्रियाणां पार्श्वे मनः अपि वर्तते। मनः इन्द्रियं वा न वा इति कश्चित् वादः वर्तते। मनः अपि इन्द्रियम् इति केचन वदन्ति, मनः इन्द्रियं न भवति इति केचन वदन्ति। इत्येवं वयम् अत्र वेदान्तपरिभाषाग्रन्थे वयं द्रष्टुं शक्नुमः, परन्तु अत्र इदानीं न प्रविशामः। मनःषष्ठानि इन्द्रियाणि मनसा सह षट् संख्याकानि इति स्वीकरणीय। मनसा सह षट् संख्याकानि इति एव। मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि स्वीकृत्य कर्षति। प्रकृतिस्थानि इत्युक्ते इन्द्रियाणि कुत्र सन्ति, मनः इन्द्रियाणि कुत्र सन्ति इत्युक्ते एकवारं पुनः स्मरामः। किं, प्रकृतेः महतो अहङ्कारात् पञ्च तन्मात्राणि इत्येवं वर्तते खलु। पञ्चतन्मात्रेभ्यः पञ्चभूतानि इत्येवं वर्तते खलु। पञ्चतन्मात्रेभ्यः एव पञ्च इन्द्रियाणि भवन्ति। आकाशस्य तन्मात्रा वशात् तन्मात्र तः किं श्रोत्रेन्द्रियं भवति, किम् अन्यत् वायोः तन्मात्र रूपेण अस्माकं स्पर्शेन्द्रियं भवति। भूमेः तन्मात्र तन्मात्र रूपान्तरं प्राप्य अस्माकं भूमिः इत्युक्ते घ्राणेन्द्रियं भवति। इत्येवम् अस्माकम् इन्द्रियाणि कुत्र सन्ति इत्युक्ते प्रकृतौ एव सन्ति। अस्माकम् इन्द्रियाणि, पञ्च इन्द्रियाणि प्रकृतौ एव सन्ति। एवमेव मनः अपि कुत्र अस्ति, मनः अपि सर्वेषां किं तन्मात्राणां, भूततन्मात्राणां सात्विकांशेभ्यः, सात्विकांश तत्रापि सात्विकांश राजसांश एवमेव तामसांश इति वर्तते खलु। सात्विकांश सर्वेषां पञ्चभूतानां पञ्च सूक्ष्मभूतानां सात्विकांशानां समाहारेण मनः भवति। सात्विकांशाः भिन्नभिन्नरूपेण यदा वर्तन्ते, भिन्नभिन्नरूपेण यदा परिणमन्ति तदा इन्द्रियाणि जायन्ते इत्येवम्।
पञ्च तेषामेव किं स्थूलभूतानि तामसांशः तामसांशरूपेण शरीरमु अस्माकं स्थूलशरीरं निर्मितं भवति इति अस्माभिः पठितमस्ति। एवमेव इन्द्रियाणि कुत्र सन्ति, इन्द्रियाणि मनः कुत्र सन्ति इत्युक्ते प्रकृतौ एव सन्ति एतानि सर्वाण्यपि। प्रकृतिस्थानि सर्वाणि कर्षति, कर्षति इत्युक्ते आकर्षति, स्वीकरोति, देहसम्पादनार्थं स्वीकरोति। केवलं सूक्ष्मशरीरमेव सुखदुःखान् न अनुभवति खलु। सूक्ष्मशरीरं किमपि कर्म करणीयं चेत् स्थूलशरीरस्य अपेक्षा वर्तते। केवलं मनः वर्तते, केवलम् इन्द्रियाणि सन्ति इत्युक्ते किं तत्र केवल सूक्ष्मशरीरेण कार्यं न चलति, केवलस्थूलशरीरेणापि कार्यं न चलति। केवलस्थूलशरीरं रक्तमांसादिकं शरीरं वर्तते चेत् कार्यं न घटति। तत्र स्थूलसूक्ष्मशरीरयोः मेलनेन एव वयं कर्माणि कुर्मः। तत्र सूक्ष्मशरीरम् इत्युक्ते तत्र प्राणशक्तिः अपि वर्तते। तूष्णीं मृतदेहे किं वर्तते, प्राणः नास्ति, प्राणशक्तिः नास्ति, इन्द्रियाणि न सन्ति, मनः नास्ति। एवं मन इन्द्रिय यदि कर्मफलभोगार्थं शरीरं स्वीकरणीयं, पूर्वकर्म वर्तते, कर्मफलं भोक्तव्यं वर्तते, कर्मफलं भोक्तव्यमस्ति चेत् किं करणीयं, शरीरं स्वीकरणीयम्। अत एव प्रकृतिस्थानि इन्द्रियाणि स्वीकृत्य कर्षति इत्युक्ते आकर्षति, इट् अट्राक्ट्स्, इट् आकर्षति, अट्राक्ट्स् इति इत्येवम् आकृष्य आकृष्य स्थूलशरीरं गृह्णाति इति। स्थूलशरीरं गृहीत्वा तत्र स्थूलरूपेण तत्र वर्तते इति। इदानीं कथम् अंशः इति प्रश्नः वर्तते। ममैव अंशः, निरवयवं खलु ब्रह्म इत्युक्ते, निरवयवं अनन्तं निरवयवं। ब्रह्मणि विभागाः सन्ति वा इत्युक्ते विभागाः न सन्ति। कथम् इत्युक्ते अविद्यया कल्पितः भागः इति इदानीं किञ्चित् पठनीयमस्ति। अविद्यया कल्पितः विभागः इति शङ्कराचार्याणां भाष्ये स्थूलरूपेण ते लिखितवन्तः। अत्र कथम् अंशः, यथा जलसूर्यकः सूर्यांशः इति लिखन्ति। जलसूर्यकः सूर्यकः इत्युक्ते प्रतिबिम्बः इत्येव। कप्रत्ययः, अल्पार्थे कप्रत्ययः इति वर्तते खलु। एवं जलसूर्यकः इत्युक्ते किमपि जलपात्रं वर्तते, जलपात्रे सूर्यस्य प्रतिबिम्बः वर्तते। सूर्यः लघुसूर्यरूपेण अर्थात् अत्यन्तम् अल्पसूर्यरूपेण तत्र जले प्रविष्टः इति। एवमेव यथा जलसूर्यकः सूर्यांशः, जलनिमित्त अपाये सूर्यमेव गत्वा न निवर्तते। जलनिमित्त अपाये इत्युक्ते यदा जलं शुष्कं भवति, उदाहरणतया किमपि जलाशयः वर्तते, यावत्पर्यन्तं जलं वर्तते तावत्पर्यन्तं सूर्यस्य प्रतिबिम्बं द्रष्टुं शक्नुमः। यदा जलं किं सर्वमपि तत् तटाकं शुष्कं भवति इति चिन्तयतु। यदि तटाकः शुष्कः भवति, शुष्कः इत्युक्ते गेट्स् ड्रैड् औट्, तदानीं जलाशयः नास्ति, यदा जलं नास्ति तदा प्रतिबिम्बः नास्ति अपि नास्ति। एवमेव यदा उपाधिः अपगच्छति, अस्माकम् उपाधिः वर्तते खलु, देहेन्द्रियसङ्घातः उपाधिः, उपाधिः कदा अपगच्छति, ज्ञानानन्तरमेव अपगच्छति। अत एव अयं श्लोकः केषां विषये इत्युक्ते ये जनाः ज्ञानं न प्राप्तवन्तः। पूर्वश्लोकेषु तद् गत्वा तद्धाम परमं नम अध्यात्मनित्याः विनिवृत्तकामाः इति सर्वमपि ये जनाः ज्ञानं प्राप्नुवन्तः। परन्तु ये जनाः ज्ञानम् अप्राप्ताः, ये जनाः सामान्याः, अन्येषां तेषां सर्वेषां किं भवति इत्युक्ते एवं भवति। एते सर्वे अपि फलप्राप्ति कारणात् प्रकृतिस्थानि इन्द्रियाणि स्वीकृत्य पुनः देहं प्राप्नुवन्ति। अंशविषये इदानीं द्रष्टव्यम्। जलसूर्यकः सूर्यांशः, जलनिमित्त अपाये, जलमिति निमित्तं वर्तते खलु, जलनिमित्त अपाये इत्युक्ते जलम् अत्र उपाधिः। एवमेव अस्माकं देहेन्द्रियसङ्घातः उपाधिः। देहेन्द्रियसङ्घातस्य अपाये इत्युक्ते अपगच्छति, अपगच्छति इति। सूर्यमेव गत्वा न निवर्तते। यदा उपाधिः अपगच्छति तदानीं किं भवति, प्रतिबिम्बस्य किं भवति, प्रतिबिम्बः बिम्बे एव लीनं भवति, प्रतिबिम्बः बिम्बे एव लीनं भवति।
अन्यत् उदाहरणमपि ते ददति। एवमेव यथा घटाद्युपाधिपरिच्छिन्नो घटाद्याकाशः आकाशान्तः सन् घटादिनिमित्तापाये आकाशं प्राप्य न निवर्तते इति। घटा घटाकाशः महाकाशः इति उदाहरणम् अस्माभिः मया एकवारम् उक्तमिति मन्ये। घटाकाशः इत्युक्ते उदाहरणतया किमपि किमपि पात्रं स्वीकरोतु। घटः इत्युक्ते नीड् नाट् गो टु ए पाटर् कुलालस्य समीपं गत्वा घटम् आनेतव्यम् इति न वदामि। कुलालस्य समीपं गत्वा घटम् आनीय तत्र एक्स्प्लेन् करणीयमिति नास्ति। किमपि पात्रं स्वीकरोतु, तत्र आकाशः वर्तते, सर्वत्र आकाशः वर्तते। यदि घटः भिन्नः भवति किं भवति? घटमिति कस्मात् कारणात् स्वीकृतम् इत्युक्ते भेत्तुं शक्नुमः। यदि पात्रं वर्तते चेत् पात्रं भेत्तुं न शक्नुमः, एतत् पात्रं भेत्तव्यमिति चेत् भेत्तुं न शक्नुमः। अत एव घटं स्वीकृत्य घटं भेत्वा यद् इदानीम् आकाशः कुत्र वर्तते, इदानीम् आकाशः महाकाशे तत्र लीनः जातः। एवमेव एवमेव चैतन्यं, यत् चैतन्यम् इति बुद्धौ प्रतिबिम्बितमस्ति तत् चैतन्यम् इदानीं कुत्र गतम् इत्युक्ते सर्वत्र चैतन्यं वर्तते एव। महाचैतन्ये तत्र लीनं जातं। यथा तरङ्गः समुद्रे लीनं गच्छति, तरङ्गः इति वदति वर्तते, तरङ्गः एवं गत्वा समुद्रे लीनं गच्छति। एवमेव घटाकाशः महाकाशे लीनं गच्छति। प्रतिबिम्बः जले दृश्यमानः प्रतिबिम्बः सूर्यबिम्बे लीनं गच्छति। एवमेव अत्रापि भवति इति। इदानीम् एकं पश्यामः। तत्र घटाद्याकाशः आकाशांशः, आकाशान्तः न, आकाशांशः सन् किं भवति? घटादिनिमित्त अपाये आकाशं प्राप्य न निवर्तते। यदा घटं भिन्नं भवति तदा एवम् आकाशमेव प्राप्नोति इति। यद्गत्वा न निवर्तन्ते इति। ननु निरवयवस्य परमात्मनः कुतः अवयवः एकदेशः अंशः इति प्रश्नः। शङ्कराचार्याः एव प्रश्नं तत्र सम्भाव्य तत्र समाधानमपि ददति। तत्र अवयवविभागः नास्ति खलु। यत् सावयवं भवति तत् विनाशि भवति। यत् सावयवम् अर्थात् अवयवाः यस्य सन्ति तत् विनाशि भवति। यत् निरवयवि तदेव अविनाशि इति। एवम् अत्र अवयवः कुत्र इत्युक्ते अविद्याकृत उपाधिपरिच्छिन्नः एकदेशः अंश इव कल्पितः इति ते लिखन्ति। अविद्यावशात् अविद्याकृत उपाधिपरिच्छिन्नः। माया अविद्या इति वदामः खलु। माया इति ईश्वरस्य विषये माया अज्ञानम् इति वदामः। अविद्या इति तत्र जीवस्य विषये अविद्या इति वदामः। तत्र अविद्यावशात् कल्पितः भागः इति अत्र स्वीकरणीयः। अत्र यदा वयं जलं बिम्ब प्रतिबिम्ब इति वदामः चेत् स एव इदमेव उदाहरणम् अनन्तरकाले बिम्बप्रतिबिम्बवादः इति वादरूपेण अन्य व्याख्याकारैः तत्र विस्तरेण लिखितमस्ति। बिम्बप्रतिबिम्बवादः इति वर्तते। एवमेव परिच्छेदवादः इति वर्तते। परिच्छेदवादः इत्युक्ते घटे आकाशः परिच्छिन्न इव दृश्यते खलु। अत एव परिच्छेदवादः इत्यपि वदन्ति। बिम्बप्रतिबिम्बवादः अवच्छेदवादः इत्यपि। अवच्छेदवादः, परिच्छेद अवच्छेद एक एव। अवच्छेदवादः प्रतिबिम्बवादः इति वादद्वयं शङ्कराचार्याणां भाष्यमेव सर्वेषाम् अन्य सिद्धान्तानाम् अथवा उपसिद्धान्तानां मूलं वर्तते। उपसिद्धान्तानां मूलं तदेव। कस्यचित् मनसि बिम्बप्रतिबिम्बवादः अत्यन्तम् उत्तममिति कस्यचित् मनसि भाति। अन्यः चिन्तयति न न अवच्छेदवादः सम्यक् वर्तते इति अन्यः चिन्तयति। एवम् अस्माकं रुचीनाम् अनुसारेण वयं वादं स्वीकुर्मः। परन्तु मूलं भाष्यमेव सर्वेषां सिद्धान्तानां मूलम् इति वक्तुं शक्नुमः। एवं नीलकण्ठव्याख्यायाम् अन्यस्य श्रुतेः अपि उदाहरणं ददति ते। नीलकण्ठव्याख्यायां यथा अग्नेः क्षुद्राः विस्फुलिङ्गाः विचरन्ते, एतदपि उपनिषद्वाक्यमेव। उपनिषदि उदाहरणमस्ति। कथम् ईश्वरात् अनेके जीवाः उत्पन्नाः इत्युक्ते, ईश्वरः इत्युक्ते महान् अग्निः। उदाहरणतया यदि वयं किमपि अरण्यं गच्छामः इति, अरण्यं पश्यामः इति चिन्तयन्तु। अरण्ये महान् अग्निः भवति खलु। अरण्ये तत्र महान् अग्निः भवति। तत्र विस्फुलिङ्गाः, तत्र स्पार्कल्स् स्फुटन्ति, इतस्ततः विस्फुरन्ति।
विस्फुरन्ति इत्युक्ते आल् दिस् स्माल् स्माल् स्पार्कल्स् विस्फुरन्ति अर्थात् गेट्स् स्कैटर्ड् औट् एवमेव महतः तत्र हिरण्यगर्भब्रह्मणः एव सर्वे जीवाः तत्र सन्ति इति अर्थात् लघु लघु किम् उपाधिं स्वीकृत्य लघु लघु उपाधिं स्वीकृत्य तत्र सर्वेषु उपाधिषु अन्तःकरणरूपेण तदेव चैतन्यं प्रविष्टम् एकमेव चैतन्यं सर्वेषु उपाधिषु प्रविष्टम् इति अत्र विषयः। नीलकण्ठव्याख्यायां यथा अग्नेः क्षुद्रा विस्फुलिङ्गाः विचरन्ते एवमेव एतस्मादात्मनः सर्वे एव आत्मानो व्युच्चरन्ति इति ते तत्र उपनिषद्वाक्यं तत्र उदाहरन्ति। सर्वे जीवाः अपि उपाधिवशात् परिच्छिन्नाः एव। यदा उपाधिः नश्यति तदानीम् उपाधि यदा विलयं भवति तदानीं किं भवति जीवः ब्रह्म इव भवति इति अत्र विषयः। इदानीम् अत्र स्थापयामः। एवं शरीरप्राप्त्यर्थं मनुष्याः इन्द्रियाणि स्वीकृत्य अनन्तरदेहं प्राप्नुवन्ति इति अस्मिन् श्लोके वर्तते। अग्रिमश्लोकम् अग्रिमकक्षायां पश्यामः। कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य। तर्हि विरमामः। हरिः ओम् तत्सत्।